सर्वेभ्यः अष्टाध्यायिकक्षार्थं स्वागतम्। कक्षायाः प्रारम्भः मङ्गलेन क्रियते। येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौतागिरः पुंसां विमलैः शब्दवारिभिः नमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। We'll practice the second pada, then we'll have the teaching session. Those who would like to practice second pada, kindly raise your hands. जानकी राजाराम भगिनी। नमस्ते महोदय। नमस्कारः। अथ पाणिनीय सूत्रपाठे तृतीयाध्याये द्वितीयः पादः कर्मण्यन् ह्वावामश्च आतोनुपसर्गे कः सुपिस्तः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समीख्यः गापोष्टक हरतेरनुद्यमने च वयसि च आङ्गीताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षसेनादायेषु च भिक्षासेनादायेषु च भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वं कर्तरि कृण्यो हेतुत्ताच्छील्यानुलोम्येषु दिभा। एकनिमिषं महोदय, तद् किञ्चित् बृहत् नास्ति, एकनिमिषम्। दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दि किं लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्यत्तद्धनुररुषो कर्मणि ब्रतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ। अलम् नमस्ते, धन्यवादाः। धन्यवादः महोदय। चित्रा श्रीकान्त भगिनी। नमस्कारः महोदय। अहं नमस्कारः। प्रथमतः 21 21 तः। दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दी किं लिपि लिबि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंगा बाह्वहर्यत्तदनुररुषु कर्मणि यत्तदनुररुषु कर्मणि भृतौ न शब्दश्लोक कलह गाता वैरचाटु सूत्र मंत्र पदेषु स्तंभशकृतोरिन् हरतेर्धृतिनाथयोः पशौ फले ग्रहिरात्मंबरिश्च छन्दसि वनसन रक्षिमताम् एजे कश नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाब्रे लिहः परिमाणे पचः
मिथनखे च विद्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मदपाणि उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदः कच् द्विषत्परयोस्तापेः वाचि यमो व्रते पूः अग्रे पठामि वा अलं महोदय? भगिनि, अलं, धन्यवादाः। महोदय अहं धन्यवादः महोदय। मम एकः सन्देहः अस्ति। गापोष्टक् हरतेरनुद्यमे तत्र हलन्त अन्तम् अस्ति चेत् यदा वयं गापोष्टक् इति क इति ध्वनिः श्रूयते, तत् साधु वा न वा गापोष्टक् इति वक्तव्यं वा? उभयमपि साधु। गापोष्टक् टक् इति कथने वस्तुतः ककारद्वयम् उच्यते। Basically, you're telling two kakaras, that is also right, or gaposhtak is also right. Okay. That ukara sound like when we chant, we recite shlokas, we have such the thing. Many it is places not ukara. It is not ukara. It is not gaposhtaku. It is gaposhtak. Tak. So it is allowed. It is a yes, good yes. practice only. Oh. Yes. So this doubt I had for a long period, so I wanted to clarify. Dhanyavada Madhya. Dhanyavada. Raghavendra Madhya. Namaste Madhya. Namaste. 21 onwards, right? Diva vibha prabha nasha nisha भास्कारान्तानन्तादि बहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्वहर्यत्तद्धनुररुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैरचाटु सूत्र मंत्र पदेषु स्तंभ शक्रतोरिन हरतेर्धृतिनाथयोः पशौ फले ग्रहिरात्मं भरिश्च छन्दसि वनसनरक्षिमथाम् एजे खश नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाब्रेलिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदः कच द्विषत्परयोस्तापेः वाचि यमो व्रते सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः अलं महोदय, अलं, धन्यवादाः, सम्यक्। अनुराधा भगिनी. नमस्कार. Namaskar. From where to start? You can start from 41. 41. पुः सर्वयोर्दारी सहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्ति भयेषु कृयः क्षेम प्रियमद्रेण च आशिते भुवः कर्णभावयोः संज्ञायां भ्रूतृवृजिधारि सहित पिदमः गमश्च अन्त्यात्यन्त्याध्वदूरपार सर्वानन्तेषु डहः आशिषिहनः अपे क्लेशतमसोः कुमारशीर्षयोर्निनीः लक्षणे जायापत्योष्टक अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनी आढ्य
सुभग स्थूल पलित नग्न नग्न आंध्र प्रियेषु च्वर्थेष्वच्वौ क्रूयकरणे ख्युन् कर्तरी भुव खिष्णुच्च खूकयौ. Screen, can you make the screen up little bit? स्पृशोनुदके क्विन् ऋत्विग्दधृक् स्त्रग्दिक् उष्णिष् गञ्चु युजि कृञ्चाञ्च त्यदादिषु दृशो नालोचने कैच सत्सु द्विषद् द्रुह दुह युज विद भिद छिद जिनी राजमुपसर्गेऽपि क्विप् भजोन्विः. धन्यवादाः. धन्यवाद. हेमावती शङ्कर 61. एकनिमिषम्. सत्सु द्विष् द्रुह दुह युज विद भिदच्छिद जिनीराजामुपसर्गेऽपि क्विप भजोन्विः छन्दसि सह वहश्च कव्यपुरीशपुरीष्येषु न्युट हव्येनन्तः पादं जनसन खनक्रमगमो विट अदो नन्ने क्रव्ये च दुहः घश्च मन्त्रे श्वेतवहोक्थ शस्पुरोडाशोण्विन अवे यजः विजुपे छन्दसि आतोमनिक्वनिपश्च अन्येभ्योऽपि दृश्यन्ते क्विप च स्थः च सुप्यजातौ निर्निस्ताच्छील्ये कर्तर्युपमाने व्रते अलम वा 80 हो गया. धन्यवादाः महोदय. Anyone else would like to join? Kindly raise your hand. Akhila भगिनी. नमस्ते महोदय. नमस्कारः. बहुलमाभीक्ष्णे मनः आत्ममाने खश्च भूते करणे यजः कर्मणि हनः ब्रह्मभ्रूणवृत्रेषु क्विप बहुलं छन्दसि सुकर्म पापमन्त्रपुण्येषु कृञः सोमे सुञः अग्नौ चेः कर्मण्यज्ञाख्यायां कर्मणि निर्विक्रियः दृशेः क्वनिप राजनियुधि कृञः सहे च सप्तम्याञ्जनेर्डः पञ्चम्याम जातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यते. धन्यवादाः. सम्यक् उक्तम्. धन्यवादः महोदय. धन्यवादः. सन्दाल पद्मावती भगिनी. क्षम्यतां म्यूट् कर्तुं किञ्चित् श्रूयते वा महोदय? श्रूयते. कर्मण्यन् वावामश्च आतोनुपसर्गे कः सुपिस्था तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समीक्ष्य गापोष्टत् हरतेरनुद्यमनेच् वयसि च आनितच्छील्ये अर्हः ताच्छील्ये
अर्हः स्तम्भकर्णयोरमिजपोः शमिधातो संज्ञायाम् अधिकरणे शेते चरेष्टः भिक्षासेनादयेषु च सेनादायेषु च भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृयहेतुतच्छील्यानुलोम्येषु क्रियो दिवा हेतुताच्छील्यानु कृयो हेतुताच्छील्यानुलोम्येषु ताच्छील्य दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहु भास्कारान्त भास्करारान्तानान् भास्कारान्त विभा दिवा विभा निशा प्रभा भास्करान्तानान्त नान्तादि बहुनादि एक बार दिवा विभा निशा प्रभा भास्करान्तानान्तादि भास्करान्तानन्तादि भास्करान्तानान्तादि नन्तादि not नान्तादि दिवा विभा निशा भास्करान्तानन्तादि बहुनादि किं लिपि लिबि बलि भक्ति कर्तु चित्र क्षेत्र संख्या जंगा बाक्व हरियत् तद्धनु ररुषु ररुषु न कर्मणि भृतो न शब्द श्लोक अलं भगिनि धन्यवादः गोदा भगिनि राम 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 दिवा विभानि शा प्रभा भास्करान्तानन्तादि बहुनान्दी किं पिब लिभक्ति कर्तृचित्र संख्या जंघा बाह्व हर्यत्त धनुररुषु कर्मणि भृतौ. Can you tell that sutra again? Yeah. दिवा विभानि शा प्रभा भास्करान्तानन्तादि बहुनान् किं पिलिबिप लिभक्ति कर्तृचित्र क्षेत्र संख्या जंघा बाह्व हर्यत्तद्धनुरर्षु कर्मणि भृतौ न शब्दश्लोक कलह गाथा वैरचाटु सूत्रमन्त्रपदेषु स्तम्भशकृतोरिन् हरतेर्धृतिनाथयोः पशौ फले ग्रहिरात्मम्भरिश्च छन्दसि वनसनरक्षिमथाम् एजेः खश नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रेलिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मदपानिन्धमाश्च प्रियवशे वदः खच द्विषत्परयोस्तापेः वाचि यमो व्रते पूः सर्वयोर्दारि सहोः सर्वकूलाभ्रतरि. धन्यवादः. सुब्बलक्ष्मी भगिनी. नमस्कारः आचार्य. नमस्कारः. 41 खलु? आम्. पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीशेषु कषः मेघर्तिभयेषु कृञः क्षेमप्रियमद्रेण् च
आशिते भुवः कर्णभावयोः संज्ञायां भ्रूतृवृजिधारि सहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपार सर्वानन्तेषु डः आशिषिहनः अपेक्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टक अमनुष्यकर्तके च शक्तौ हस्तिकपाटयोः पाणिघटाडघौ शिल्पिनि आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्वयर्थेष्वच्वौ क्रुयः करणीख्युन् कर्तरि भुवः कृष्णुच Here, प्रियेषु च्व्यर्थेष्वच्वौ. अस्तु एकवारं पुनः पठामि आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ क्रुयः करणे ख्युन् सम्यक् वा महोदय सम्यक् अस्तु कर्तरि भुवः किष्णुश्च खुकयौ कर्तरि भुवः किष्णुश्च खुकयौ स्पृशोनुदके क्विन् ऋत्विक्तदृक्स्रग्दिग् उष्णिगञ्जुयुजि कृञ्चाञ्च त्यदादिषु दृशोनालोचने कैञ्च सत्सूद्विषद्रुहदुहयुजविदभिदच्छिद नीराजामुपसर्गेऽपि क्विप् भजोण्विः अलं धन्यवादः अन्यः कोऽपि वदति वा सुब्रह्मण्य महोदय नमस्कारः महोदय नमस्कारः 61 सस्सुद्विष द्रुह युजि युज वेदच्छिद जनीराजमुपसर्गेऽपि क्विपु भजेण्विः यस सर भजोण्विः छन्दसि सहः वहश्च कव्यपुरीषु पुरीष्येषु न्युटो अव्येनन्तपादं जनसनखनक्रमगमो विटु अदो नन्ने क्रव्ये च दोहकप्गश्च मन्त्रे श्वेतवहोक्त शष्पुरोडाशोऽन्विन् अवेयजः विजुपे छन्दसि आतो मनिन् क्वनिपश्च अन्येभ्योऽपि दृश्यन्ते पिप्च स्तक्कच सुप्यजातौ निनिस्ताचिल्ये कर्तृर्युपमाने व्रते बहुलमाभीक्ष्ण्ये मनः आत्ममाने कश्च भूते अलं महोदय धन्यवादः नमस्कारः सुजाता भगिनी नमस्ते महोदय नमस्कारः बहुलमाभीक्ष्ण्ये मनः आत्ममाने खश्च भूते करणे यजः कर्मणि हनः ब्रह्मभ्रूणव्रतेषु क्विपो ब्रह्मभ्रूणव्रत्रेषु क्विपो बहुलं छन्दसि सुकर्म पापमन्त्रपुण्येषु क्रियः सोमे सुयः अग्नौ छेः कर्मण्यज्ञाख्यायां कर्मणि निविक्रियः दृशे क्वनिप राजनियुधिक्रियः सहे च सप्तम्याञ्जनिर्डः पञ्चम्यामजातौ
उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्वेष्वपि दृश्यते निष्ठा। धन्यवादः। धन्यवादाः। अन्यः कोऽपि अभ्यस्तुम् इच्छति वा? Is there anyone else who would like to act? अहं कर्तुम् इच्छामि। वदतु। 100 शततः वा? नैव, एकतः। एकतः प्रारम्भतः किल? आम्। अस्तु। कर्मण्यन् वावामश्च अतोनुपसर्गे कः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समीख्यः गापोष्टक हरतेरनुद्यमने च वयसि च आङ्गिताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि क्रियो हेतुताच्छील्यानुलोम्येषु दिवा विभानिशा प्रभा भास्करान्तानन्तादि बहुनान्दीकि किं लिपिलिबिबलि भक्ति कर्तृचित्रक्षेत्र संख्या जंघा बाह्वहर्यतद्धनुररुषु कर्मणि भृतौ न शब्दश्लोककलह गाथा वैरचाटु सूत्रमन्त्रपदेषु दम्भशकृतोरिन् हरतेर्धृतीनाथयोः पशौ फले ग्रहिरात्मम्भरिश्च छन्दसि वनसनरक्षिमथां ये जेहे खश नासिकास्तनयोर्माधेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रे लिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदः खच द्विषत्परयोस्तापेः वाचि यमो व्रते अलम्। धन्यवादाः। धन्यवादः महोदय। Anyone else who would like to chant? अन्यः कोऽपि वक्तुमिच्छति वा? श्रीविद्या। श्रीविद्या। Ram. Can I start from 40? Yes. To 40 can No, from 1 to 40. Okay. You can start. कर्मण्यन् वावामश्च आतोनुपसर्गे कः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिख्यः गापोष्टक हरतेरनुद्यमने च वयसि च आङ्गिताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि कृञो हेतुताच्छील्यानुलोम्येषु दिवा विभानिशा प्रभा भास्करान्तानन्तादि बहुनान्दीकिं लिपि बलि भक्ति कर्तृचित्रक्षेत्र संख्या जंघा बाह्वहर्यतद्धनुररुषु कर्मणि भृतौ
न शब्दश्लोकः कलहगाथा वैरचाटुसूत्रमन्त्रपदेषु सम्भाषकृतोरिन् हरदेर्धृतिनाथयोः पशौ फले ग्रहिरात्मं भरिश्च छन्दसि मनसररक्षिमथाम् एजे खश नासिकास्तनयोर्ध्मधेटोः नाडीमुष्ट्योश्च उदिकूले रुजिबहोः वहाभ्रेलिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदः खच द्विषत्परयोस्तापे वाचियमो व्रते भूः सर्वयोर्दारितहोः। अस्तु, सम्यक् उक्तं, धन्यवादाः। Now we'll start with the पाठं. स्नेहा अस्ति वा? अस्मि महोदय। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये द्वितीयः पादः। कर्मण्यण् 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 वावामश्च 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 आतोनुपसर्गे कः आतोनुपसर्गे कः आतोनुपसर्गे कः सुपिस्थः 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 तुन्दशोकयोः परिमृजापनुदोः तुन्दशोकयोः परिमृजापनुदोः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः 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 समिख्यः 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 गापोष्टक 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 हरतेरनुद्यमनेच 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 वयसि च वयसि च वयसि च आङिताच्छील्ये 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 अर्हः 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 स्तम्भकर्णयोरमिजपोः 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 शमिधातोः संज्ञायाम् शमिधातोः संज्ञायां शमिधातोः संज्ञायाम् अधिकरणे शेतेः अधिकरणे शेतेः अधिकरणे शेतेः चरेष्टः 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 भिक्षासेनादायेषु च भिक्षासेनादायेषु च भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पुरोग्रतोग्रेषु सर्तेः पुरोग्रतोग्रेषु सर्तेः ऊर्ध्वे कर्तरि पूर्वे कर्तरि पूर्वे कर्तरि कृञो हेतुताच्छील्यानुलोम्येषु कृञो हेतुताच्छील्यानुलोम्येषु कृञो हेतुताच्छील्यानुलोम्येषु दिवा विभानिशा प्रभा भास्कारान्तानन्तादिबहुनान्ती किं लिपि लिपि बलिभक्तिकर्तृचित्रक्षेत्रसङ्ख्या जङ्घावाह्वहत्यत्तद्धनुररुषु
दिवा विभा निशा प्रभा भास्कारान्तानन्तादिबहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जङ्घा बाह्वहर्यत्तद्धनुररुषु दिवा विभा निशा प्रभा भास्कारान्तानन्तादिबहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जङ्घा बाह्वहर्यत्तद्धनुररुषु कर्मणि भृतौ कर्मणि भृतौ न शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु न शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु न शब्दश्लोककलहगाथा वैरचाटुसूत्रमन्त्रपदेषु स्तम्भशकृतोरिन् हरतेर्धृतिनाथयोः पशौ फले ग्रहिरात्मं भरिश्च छन्दसि वनसनरक्षिमथाम् एजेः खच नासिकास्तनयोर्ध्माधेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रेलिहः परिमाणे पचः मितनखे च विध्वरुषोऽस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरम्मदपाणिन्धमाश्च प्रियवशे वदः खच द्विषत्परयोस्तापेः वाचियमो व्रते पूः सर्वयोर्दारिसहोः सर्वकूलाभ्रकरीषेषु कषः मेघर्तिभयेषु कृञः क्षेमप्रियमद्रेण्च आशिते भुवः कर्णभावयोः संज्ञायां भृतृवृजिधारिसहितपिदमः गमश्च अन्तात्यन्ताध्वदूरपारसर्वानन्तेषुडः आशिषिहनः
अपेक्लेशतमसोः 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 कुमारशीर्षयोर्निनिः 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 लक्षणे जायापत्योष्टक् लक्षणे जायापत्योष्टक् लक्षणे जायापत्योष्टक् अमनुष्यकर्तृके च अमनुष्यकर्तृके च अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः शक्तौ हस्तिकपाटयोः शक्तौ हस्तिकपाटयोः पाणिघताडघौ शिल्पिनि पाणिघताडघौ शिल्पिनि पाणिघताडघौ शिल्पिनि आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्व्यर्थेष्वच्वौ करणेक्षुन् आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्यर्थेष्वच्वौ कृञः करणेऽख्युन् आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्यर्थेष्वच्वौ कृञः करणेऽख्युन् कर्तरिभुवः खिष्णुच्छुकयो कर्तरि भुवः खिष्णुच्छुकयो कर्तरि भुवः खिष्णुच्छुकयो स्पृशोऽनुदके क्विन् स्पृशोऽनुदके क्विन् स्पृशोऽनुदके क्विन् ऋत्विग्दधृक्स्रग्दिगुष्णिगञ्चुयुजिकृञ्चाञ्च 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 यदादिषु दृशो नालोचने कञ्च त्यदादिषु दृशो नालोचने कञ्च त्यदादिषु दृशो नालोचने कञ्च सत्सूद्विषद्रुहदुहयुजविदभिदच्छिदजिनीराजामुपसर्गे भिक्विप् सत्सूद्विषद्रुहदुहयुजविदभिदच्छिदजिनी राजामुपसर्गे पिक्विप् सत्सूद्विषद्रुहदुहयुजविदभिदच्छिदजिनी राजामुपसर्गे पिक्विप् भजोन्विः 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 छन्दसि सहः छन्दसि सहः छन्दसि सहः वहश्च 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 कव्यपुरीशपुरीशे शून्युट् कव्यपुरीशपुरीष्ये शून्युट् कव्यपुरीशपुरीष्ये शून्युट् हव्येनन्तः पादम् हव्येनन्तः पादम् हव्येनन्तः पादम् जनसनखनक्रमगमोऽविट् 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 अधो नन्ने अधो नन्ने अधो नन्ने क्रव्ये च क्रव्ये च क्रव्ये च दुहः कब्भश्च दुहः कब्घश्च दुहः कब्घश्च मन्त्रे श्वेतवहोक्थशस्पुरोडाशोण्विन् मन्त्रे श्वेतवहोक्थशस्पुरोडाशोण्विन् मन्त्रे श्वेतवहोक्थशस्पुरोडाशोण्विन् अवेयजः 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 विजुपेच्छन्दसि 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 आतो मनिन्क्वनिब्वनिपश्च आतो मनिन्क्वनिब्वनिपश्च आतो मनिन्क्वनिब्वनिपश्च अन्येभ्योऽपि दृश्यन्ते अन्येभ्योऽपि दृश्यन्ते अन्येभ्योऽपि दृश्यन्ते विप्च क्विप्च क्विप्च तः कच स्थः कच स्थः कच सुप्यजातौ निनिस्ताच्छील्ये
सुप्यजातौ निनिस्ताच्छील्ये सुप्यजातौ निनिस्ताच्छील्ये कर्तर्युपमाने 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 व्रते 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 बहुलमाभीक्ष्ण्ये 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 मनः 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 आत्ममाने कश्च आत्ममाने खश्च आत्ममाने खश्च भूते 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 करणे यजः करणे यजः करणे यजः कर्मणि हनः कर्मणि हनः कर्मणि हनः ब्रह्मभ्रूणवृत्रेषु क्विप् ब्रह्मभ्रूणवृत्रेषु क्विप् ब्रह्मभ्रूणवृत्रेषु क्विप् बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि सुकर्म पापमन्त्रपुण्येषु कृञः सुकर्म पापमन्त्रपुण्येषु कृञः सुकर्म पापमन्त्रपुण्येषु कृञः सोमे सुञः सोमे सुञः सोमे सुञः अग्नौ चेः अग्नौ चेः अग्नौ चेः कर्मण्यज्ञाख्यायाम् कर्मण्यज्ञाख्यायां कर्मण्यज्ञाख्यायां कर्मणीनि विक्रियः कर्मणि विक्रियः कर्मणि विक्रियः दृशेः क्वनिप् दृशेः क्वनिप् दृशेः क्वनिप् राजनियुधि कृञः राजनियुधि कृञः राजनियुधि कृञः सहे च सहे च सहे च सप्तम्याञ्जनेर्डः सप्तम्यां जनेर्डः सप्तम्यां जनेर्डः पञ्चम्यामजातौ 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 उपसर्गे च संज्ञायाम् उपसर्गे च संज्ञायाम् उपसर्गे च संज्ञायाम् अनौ कर्मणि अनौ कर्मणि अनौ कर्मणि अन्येष्वपि दृश्यते अन्येष्वपि दृश्यते अन्येष्वपि दृश्यते अस्तु सम्यक् उक्तं धन्यवादाः धन्यवादः So we are done with the teaching. If you have any questions, please raise your hand. We can take some questions. If not, we can end today's class. यस्य कस्यापि संशयः अस्ति वा? Namaste Mahodaya. How to get this PDF? This is not a PDF. You can just go to ashtadhyayi.com. There you will get all sutras. So in ashtadhyayi.com, just put this. There are two ways of accessing this. One is when you come to ashtadhyayi.com, you see a page like this. Here in the more section, if you come to Parayanam, Ashtadhyayi Parayanam, under Sadhanani, you'll get it. So here you can select the pada, everything. Or you can directly put this link, ashtadhyayi.com/chanting. Chanting is basically Parayanam. So if you put this link also, it will work. Dhanyavadah. Ayan Mahoday. Namaskaraः Acharya. Namaskaraः. Am I audible, right? Yes, you are audible. Can you just go to Tritiya-adhyaya Prathama Padah, Sutra number 45? 45. So here I'll completely omit the pronunciation of Kakaraha, right? And just directly use the Visargaha completely and then Sakara.
No. You have to tell kakara. All the letters have to be said as it is here. Okay. Visarga also should be told, kakara also should be told, sakara also should be told. Okay, so in only the difference is that I have to say the complete visargaha instead of using the kafvau, kupvau, kafvau cha. That I shouldn't use, right? Correct. Okay. Thank you, Acharya. So, shalai gupadha danitaha ksaha. Astu. Any other question? Astu. Tarihi kakshyam atra upasamharamaha. येन अक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। लोकाः समस्ताः सुखिनो भवन्तु। सर्वेभ्यः धन्यवादाः। श्वः कक्षायां मेलिष्यामः। धन्यवादः, नमस्कारः। नमस्कारः। धन्यवादः आचार्य। नमस्कारः। धन्यवादः।